सर्वेभ्यः अद्य शिक्षावर्गस्य सप्तमः पाठः जुलै मासस्य चतुर्दशः दिनाङ्कः गुरुरेव गतिर्गुरुमेव भजे गुरुणैव सहास्मि नमो गुरवे न गुरोः परमं शिशुरस्मि गुरोर्मतिरस्ति गुरौ मम पाहि गुरो गतवर्गे वयं व्याकरणांशेषु श्चुत्वसन्धेः अभ्यासं कृतवन्तः तथा ष्टुत्वसन्धेः नियमान् ज्ञात्वा उदाहरणानि अपि दृष्टवन्तः एवमेव केषाञ्चन भगवद्गीताश्लोकानाम् अध्ययनं कृतवन्तः तत्र अभ्यासे त्रयाणाम् अपि सन्धीनां प्रश्नाः आसन् एतावता त्रयः व्यञ्जनसन्धयः अधीताः जस्त्वं श्चुत्वं ष्टुत्वम् इति तत्र ष्टुत्वसन्धिः तत्र सकारः अथवा तवर्गस्य वर्णः तस्य षकारेण अथवा टवर्गवर्णेन सह सम्बन्धः अस्ति चेत् सकारस्य षकारः आदेशः भवति तवर्गस्य अक्षराणां क्रमशः टवर्गस्य अक्षराणि आदेशरूपेण भवन्ति इति ष्टुत्वसन्धेः नियमः सकारः तवर्गः तस्य षकारः टवर्गः अनेन सम्बन्धे सकारस्य षकारः तवर्ग अक्षराणां टवर्ग अक्षराणि श टु व्याकरणे टवर्गस्य टु इति निर्देशः क्रियते अतः श टु ष्टुत्वम् इति नामधेयं भवति अभ्यासं कुर्मः ये वक्तुमिच्छन्ति कृपया हस्तम् उन्नयन्तु जगदीशः कः सन्धिः कः सन्धिः एतत् इ अस्ति परे अतः जस्त्वसन्धिः भवति वा जस्त्वसन्धिः सम्यक् जगत् ईशः जगदीशः जस्त्वसन्धिः तकारस्य दकारः तृतीयवर्णः आदेशः तपश्चर्या तपश्चर्या श्चुत्वसन्धिः सम्यक् तपश्चर्या सकारस्य स्थाने षकारः भवति तपश्चर्या श्चुत्वसन्धिः धन्यवादः अविनाश वैद्य नमस्कारं मैडम नदत् प्लस डमरु आदौ जस्वसन्धि सो तकार दकार भवति सत्यं देन् दकार देन् देर् इस् शुष्ट्वसन्धि अनन्तर शुष्ट्वसन्धि दकार डकार भवति सो नद् डमरु नद् डमरु नदड्डमरुः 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 आदौ जष्ट्वं भवति ततः ष्टुत्वं भवति सम्यक् भवति सम्यक् तत प्लस जप आदौ जष्ट्वं भवति तदनन्तरं दकार बिकम्स् जकार शुत्वसन्धि सो तज्जप तज्जपः तज्जपः सो तत् जपः जष्ट्वेन
तद् जपः भवति जपः ततः श्चुत्वं तज्जपः सम्यक् तज्जपः महालक्ष्मी नमस्ते संवत्सरास् प्लस् षष्टिः सकारा बिकम्स् शकारा देन् संवत्सरास् षष्टिः ष्टुत्वसन्धिः ष्टुत्वसन्धिना सकारस्य षकारः भवति संवत्सराष्षष्टिः मनस् प्लस् संचलं मनस् संचलं सकारा बिकम्स् शकारा सो शुत्वसन्धिः सकारस्य शकारः भवति मनश्चञ्चलम् इति श्चुत्वसन्धिः धन्यवादः नेक्स्ट् अन्ये केऽपि हस्तं न उन्नीतवन्तः किमर्थम् लता शेखरन् नमस्ते भगिनि चक्रन् डौकसे चक्रिण् डौकसे नकार बिकम्स् णकार ष्टुत्वसन्धिः ष्टुत्वसन्धिः टवर्गः किल अतः ष्टुत्वसन्धिः चक्रिण्ढौकसे नकारस्य णकारः आदेशः चक्रिण्ढौकसे महात्मन् जयसि महात्मन् जयसि श्चुत्वसन्धिः श्चुत्वसन्धिः चवर्गपञ्चमः आदेशः महात्मन् जयसि सम्यक् धन्यवादः राजेश नायर् असकृत् टङ्कनम् असकृत् टङ्कनम् श्टुत्वसन्धि श्टुत्वसन्धिः तकारस्य तकारः भवति असकृत् टङ्कनम् षष् प्लस् विधं षड् विधं जष्ट्वसन्ति जष्ट्वसन्ति सम्यक् षकारस्य डकारः भवति षड्विधम् इति जष्ट्वसन्ति सम्यक् धन्यवादः अग्रे सन्धिविच्छेदः वेणु न श्रूयते can you please test your microphone I cannot hear you न श्रूयते क्षम्यताम् एनिबडी एल्स् राव् महोदय गुड् मार्निङ्ग् श्रूयते वा हा श्रूयते सत् प्लस् टिप्पणी सट् टिप्पणी सत् टिप्पणी सत् टिप्पणी तकारस्य टकारः ष्टुत्वसन्धिः सत् प्लस् विद्या सद्विद्या ऐ थिङ्क् जष्ट्वसन्धि जष्ट्वसन्धिः सत् विद्या सद्विद्या जष्ट्वसन्धिः धन्यवादः शारदा गोपाल श्रूयते वा तत् चरित्रं तत् चरित्रं
संधि है श्चुत्व संधि सत् चरित्रम सच्चरित्रम तकारस्य चकारः श्चुत्व संधि सज्जीवनम सत् जीवन सज्जीवन जस्त्व जस्त्वं ततः जस्त्व संधि जस्त्वं जस्त्वेन सह अन्यः संधिद्वयम् अस्ति जस्त्वम् अस्ति चेत् तकारस्य दकारः भवति सद् जीवनं ततः च्युत्वं ततः श्चुत्व संधि सो सत् जीवनं तकारस्य दकारः ततः दकारस्य जकारः भवति जष्ट्वं ततः श्चुत्वम् उभयम् अस्ति धन्यवादः नन्दकुमार् नमस्ते स्यात् ढक्का स्यात् तकारान्तस्य डकारः भवति स्यात् डक्का सन्धि नाम वक्तुं न शक्नोमि सम्यक् न अपठम् श्चुत्वसन्धि यत्र टवर्गः भवति तत्र श्चुत्वम् अत्रापि आदौ जष्ट्वं ततः श्चुत्वं स्यात् ढक्का सो आदौ जष्ट्वेन तकारस्य दकारः भवति स्याद् ढक्का ततः दकारस्य डकारः स्याड् ढक्का जष्ट्वं श्चुत्वम् महत् ज्ञानं तकारस्य जकारं भवति महत् ज्ञानं महत् ज्ञानं सो अत्रापि आदौ जष्ट्वं ततः श्चुत्वं तकारस्य दकारः दकारस्य जकारः महज्ञानं धन्यवादः अन्ये बृहत् टङ्कशाला बृहत् ज्येष्ठसन्धि बृहद् दकार टु टकार ष्टुत्वसन्धि न अत्र तु साक्षादेव यतोहि मृदुव्यञ्जनं नास्ति किल टङ्कशाला ट इति बृहत् टु बृहत् सम्यक् सो साक्षात् तकारस्य टकारः भवति श्चुत्वसन्धिः इष्टिः न ज्ञायते चिन्तयतु इष् इति पूर्वपदम् अग्रे किं सन्धि इट्स् अ वेरि स्पेशल् केस् वेर् द सन्धि इस् आन् द सेकेण्ड् पार्ट् नाट् इन् द फस्ट् पार्ट् इस् इन् द चेञ्ज् इस् इन् द सेकेण्ड् पार्ट् इष् प्लस् त्रि बिकम्स् इष्टि करेक्ट् इष् प्लस् त्रि सो takara preceded by shakara so then also it changes to takara so ish tihi ishtihi shtutva sandhi so shtutva and shtutva are two sandhis where this can happen that is you can have the transformation both in the previous and the following parts samanyatah sandhau tatha na bhavati पूर्वं यदस्ति तत् पूर्वमेव भवेत् उत्तरत्र यदस्ति तद् उत्तरत्र एव भवेदिति सामान्यतः भवति किन्तु श्चुत्वसन्धौ श्चुत्वसन्धौ च उभयथा अपि भवति अपि च अयं सन्धिः पदस्य मध्ये सन्धिः अस्माभिः आदौ ज्ञातं सन्धिः केवलं द्वयोः पदयोः भवति इति नास्ति वर्णयोः भवति अतः एकस्मिन्नेव पदे मध्ये सन्धिः भवति इति दृष्टवन्तः अत्रापि तथैव
ति इति प्रत्ययः, यथा कृतिः, गतिः, मतिः, भक्तिः इत्यत्र सर्वत्र ति इति प्रत्ययः अस्ति. सो क्तिन् इति उच्यते व्याकरणे. सो भुक्तिः, बहु बहवः शब्दाः सन्ति. सो इष् इति धातुः, ति इति प्रत्ययः, तत्र इष्टिः इति भवति. इष्टिः इत्युक्ते इच्छा इत्यर्थः अस्ति. किन्तु विशिष्य यज्ञस्य विषये उच्यते. किमपि इच्छापूर्वकं यज्ञः क्रियते, यथा पुत्रं पुत्रार्थम् इष्टिः इत्युच्यते. सो इष्टि यज्ञः इत्यर्थे अपि प्रयोगः अस्ति. पुत्रकामेष्टिः, अन्याः अपि इष्टयः सन्ति. सो अग्रिमं रामानुजं. नमस्ते. यज्ञः यज् प्लस् नः शुत्वसन्धि, नकारस्य स्थाने ज्ञा भवति. सम्यक्. सो अत्रापि तथैव, न इति प्रत्ययः. सो यज् नः, नकारस्य ञकारः भवति. सो ज्ञ इस् अ काम्बिनेशन् आफ् चकार अण्ड् ञकार. सो यज्ञः शुत्वसन्धिः. मरुद्भिः तकारस्य स्थाने दकारः भवति, जश्वसन्धि. मरुत्भिः तकारस्य दकारः भवति, जश्वसन्धिः. सम्यक्. सो एतानि त्रीणि अपि उदाहरणानि, इष्टिः, यज्ञः, मरुद्भिः, एकस्मिन् पदे सन्धिः भवति इति दर्शयितुम् एव दत्तम्. सो पदस्य केवलं पदद्वयं भवेत् इति नास्ति, एकस्मिन् एव पदे भवति, सर्वत्र भवति, उदाहरणार्थं प्रदर्शितम्. अत्र सन्देहद्वयं केनचित् पृष्टम्. इष्टिका इति ब्रिक्, इष्टिका इति पदं ब्रिक् इत्यर्थे अस्ति. सत्यम्. किन्तु अत्र प्रत्ययः ति, ति प्रत्ययः क्रियां बोधयति सामान्यतः. सो इष्टिः इच्छारूपा क्रिया इति पदस्य साक्षात् अर्थः. सो शश् विधं पुनः वदतु इति, तत्तु जष्ट्वसन्धेः नियमे दृष्टं. षकारस्य सामान्यतः वर्गीयव्यञ्जनानां वर्गस्य तृतीयं व्यञ्जनम् आदेशः भवति इति दृष्टं. तत्रैव षकारस्यापि जष्ट्वं भवति. षकारस्य जष्ट्वं भवति चेत् डकारः भवति इति नियमः. सो तवर्गाक्षराणां तवर्ग तृतीयः दकारः. सो कवर्गस्य गकारः, चवर्गस्य जकारः, टवर्गस्य डकारः, तवर्गस्य दकारः, पवर्गस्य बकारः इति वर्गीयव्यञ्जनानां जष्ट्वसन्धिः. षकारस्यापि जष्ट्वं भवति, षकारस्य डकारः इति नियमः. द्वितीयः प्रश्नः आसीत् तच्छाया इत्यत्र तकारस्य चकारः किमर्थं भवति, छकारः किमर्थं न भवति इति प्रश्नः. तत्र आदेशः कः आदेशः भवेदिति द्रष्टुम् अग्रिमवर्णः, अग्रिमवर्णं न पश्यामः. सो तत् छाया, द आदेश डिपेण्ड्स् ओन्ली आन् वाट् वि आर् रीप्लेसिङ्ग् एण्ड् नाट् वाट् इस् देर्. सो वयं तकारस्य स्थाने आदेशं कुर्मः. तकारस्य सर्वदापि चकारः एव भवति, तकारस्य अन्यः कोऽपि वर्णः न भवति. श्चुत्वसन्धिः इत्युक्ते वेदर् तकार इस् फालोड् बै श आर् च, छ, झ, झ, ञ, any of the letters, the adesha is chakara, right? So
अतः तच्छाया इत्यत्र तकारः अस्ति अतः चकारः एव भवति इति उत्तरम् अवगतं वा केन पृष्टम् महेश्वरी भगिनि अवगतम् अस्तु तकारः चकारः भवति तकारस्थाने चकारः भवति सत्यं क्षम्यतां वदतु चा अस्ति वा तत् वयं न अस्तु तत्र शकारः अस्ति चेदपि तत् शक्तिः तत् शक्तिः सो तत्र किं वा भवतु तकारस्य चकारः एव भवति अस्तु अन्य प्रश्नः अस्ति महज्ञानं महत् प्लस् युज् ज्ञानम् और् महत् प्लस् ज्ञानं किं भवति अत्र महत् ज्ञानमेव प्रीवियस् स्लैड् तत्र ज्ञकारः इत्युक्ते सर्वत्र ज्ञा इस् ज प्लस् ज्ञा जक ज्ञा इति एकं एकः वर्णः न ज्ञा इत्युक्ते सर्वत्र जकारः ञकारः संयुक्ताक्षरः सः वि आर् डूयिङ्ग् द सन्धि बिकास् देर् इस् अ जकार देर् द फस्ट् लेटर् ज्ञा इस् अ कम्पौण्ड् लेटर् ज्ञा इत्युक्ते सर्वत्र जकारः ञकारः तयोः संयोगः एव ज्ञा सो वस्तुतः तत्र वर्णः जकारः अत्र युज् ज्ञानं यु हेव् रिटन् युज् ज्ञानं देर् बट् इट् इस् युज् न रैट् महत् प्लस् युज् ज्ञानं फस्ट् ज देर् इस् फ्रम् द तकार करेक्ट् तकार बिकमिङ्ग् जकार सेकेण्ड् वन् इस् द ज्ञानम् या बट् द एस् यु हेव् रिटन् द स्प्लिट् इन् द महत् प्लस् यु नो plus nya you have written but it plus ij I understood but the splitting of that mahat plus after the plus you have written ij plus nya typing error that is a typing error sorry okay so it is mahat plus jnanam correct satyam satyam sorry I'll cut dhanyawad okay so, I didn't see that I'm sorry So it is mahat plus jnanam ityeva. There is no extra jakara there. Keshanchana padanam artham navagatam ityuktam. Jagadishaha, jagataha ishaha, the lord of the world. Tapascharya, ittu jnayate, tapasaha charya. So the act of penance is called tapascharya. Nadad damaruhu, damaruhu, drum. नदति नाम शब्दं करोति इत्यर्थः सो शब्दं कुर्वन् डमरुः नदड्डमरुः तत् जपः तज्जपः तस्य जपः इत्यर्थः तस्य मन्त्रस्य कस्यचित् जपः इत्यर्थः संवत्सराः षष्टिः द 60 संवत्सरास् मनश्चञ्चलं सो मनः चञ्चलं ज्ञायते सो द मैण्ड् विच् इस् वेरि फिकल् चक्रिन् ढौकसे ढौकसे इत्यस्य गच्छसि इत्यर्थः चक्रिन् इति सम्बोधनं सो हे चक्रिन् त्वं गच्छसि इत्यर्थः महात्मन् सम्बोधनं जयसि सो यु आर् विक्टोरियस् असकृत् टङ्कनं टङ्कनं टैपिङ्ग् आर् मिण्टिङ्ग् सो असकृत् सकृत् इत्यस्य एकवारम् इत्यर्थः असकृत् न एकवारं बहुवारं टङ्कनम् इत्यर्थः षड्विधं तत्तु ज्ञायते सट्टिप्पणी उत्तमटिप्पणी टिप्पणी इस् अ कमेण्टरि आर् नोट्स् सो सट्टिप्पणी सद्विद्या सर्वत्र सत् इत्यस्य उत्तमम् इत्यर्थः सो सद्विद्या सच्चरित्रं चरित्रं द कोण्डक्ट् आफ् अ पर्सन् सज्जीवनं स्यात् ढक्का ढक्का स्यात् So it may be a dhakka. So it's, I mean, it doesn't have any word meaning by itself. Vakya kutra chirupayujyate. Mahajnanam nyayate. Brihat tankashala. Tankashala gata vargepi uktamati chintayame. It's a minting press
So where you mint coins or this one. So Brihati Tankashala, a huge press, minting press. Ishtihi Yajnaha Marudvihi Marut Shabdasya Vayuhu Ityarthaha Vayavaha Sapta Marutaha Taihi Ityartha. Agre Gacchamaha Ekam Subhashitam Asti Adhama Dhanam Icchanti Dhanam Manancha Madhyamaha Uttamaha Manam Icchanti Manohi Mahatam Dhanam Iti Subhashitam. Dhanam asti manaha. Manaha is self-respect. So there is money and there is self-respect. So adhamaha dhanam ichanti. So they look only for money. Do not care if they have self-respect or not. So some people who would do anything only for the sake of money. Dhanam manam cha madhyamaha. So mediocre people, they want both. Dhanam api bhave, manam api bhave. They will not leave everything only for money. So with self-respect, they would also like money. Uttamaha manam icchanti. But the noblemen, for them, what matters most is self-respect. So dhanam nasti chedapi chinta nasti, manam eva icchanti, manohi mahatam dhanam. So ye mahantaha tesham krate manaha. So self-respect itself is wealth. Iti kaschit shloka. So kimartham atra etat pradarshitam. Atra dhanam manam ityatra keshuchit sthaleshu makaraha likhyate. Tasmin eva shloke kvachit dhanam manam ityatra anuswaraha likhyate. So kutra anuswaraha bhavati. Kutra makaraha bhavati. So dhanam ityatra anuswaraha kutra lekhaniyaha kutra makaraha bhavati. So both are the same word. So padam tu samanam iti jnatavyam asti. So tatra ekaha sandhihi asti. Saha sandhihi anuswara sandhihi ityuchyate. Kutra anuswaraha bhavati. So sarvada adau makaraha eva bhavati. Mulam rupam tu makaraha eva. Kintu kadachit tasya makarasya anuswaraha bhavati. Kutra anuswaraha bhavati iti pashyamaha. Saha sandhihi anuswara sandhihi iti uchyate. So anuswara sandhehe niyamaha. Padante makaraha bhavet. So padasya ante makaraha sarvatra bhavati phalam dhanam ramam gurum harim yatra kutrapi padante makaraha tasya vyanjane parataha. So when the makara is followed by a consonant tada makarasya sthane anuswaraha bhavati. So if the following letter is a consonant, then we have anuswara. That is the rule. Padasya ante makaraha asti agre vyanjanam asti chet makarasya sthane anuswaraha bhavati. Udaharanam pashyamaha. Griham ityasti. Tatra agre kimapi nasti. Kevalam griham iti padam. So tatra anuswaraha na bhavati. So it is wrong to write if you are just writing words. So griham ityukte makaraha eva lekhaniyaha. Tatra anuswaraha doshaya. Griham agachati. So atra agre swaraha asti. A iti. So tatra api makaraha eva lekhaniyaha. So it is only makara. Yadatu agre vyanjanam gakaraha asti. Tada griham gachati. Tatra makarasya anuswaraha bhavati. Okay. So griham agachati, you can join it to say magachati, griham agachati. Into tatra makaraha asti iti tatparyam. Whether you write it as griham agachati or griham agachati, tatra varana vyatyayaha nasti. It is still makara and akara. Tatra anuswaraha na bhavati. Ataha makaraha prithak pradarshitaha
मागच्छति इत्यपि लिखन्तु, अनुस्वारः न लेखनीयः इत्यत्रैव तात्पर्यम्. So the very obvious question which I expected, उच्चारणे भेदः नास्ति किमर्थम् इति, वस्तुतः अस्ति. सो वस्तुतः मकारस्य उच्चारणम् ओष्ठैः क्रियते. सो मकारः ओष्ठ्यः, गृहं म, सो इट् इस् अ ओष्ठ्यवर्ण. मकारस्य उच्चारणे म इति कथ्यते. अनुस्वारः तु केवल नासिकः. So anuswara is a purely nasal sound which is not involving any this thing of the mouth. Iti yada mukhasya chalanam vina uchcharanam kriyate, kevalam nasikaya uchcharanam kriyate, saha anuswara. So it is difficult, at least in the initial stages, to perceive or produce the difference between makara and anuswara, but it is there. Definitely makara is a different letter from the anuswara. Atah uchcharane astyeva tat bhavatu kadachit samana ritya bhavati bhedaha atyantam sukshmaha. So that is why the stress here is on writing at least correctly, so we know what it is. Agre anye sandhayah api bhavanti, atra grihang gachhati iti anuswarasya punaha parivartanam api bhavati, atah nyatavyam eva. सो उच्चारणे अपि भेदः भवति, तत् अभ्यासेन साधयितुं शक्यते. विशिष्य ये सम्यक् अधीत्य उच्चारणं कुर्वन्ति तेषाम् उच्चारणे भेदः भवति. देर् ईस् अ सटल् डिफ्रेन्स् बिट्वीन् द डिफ्रेन्स् इस् सी. सो समानरीत्या आम्रम् इत्यस्ति आम्रफलं. सो आम्रम् इत्यत्र मकारः भवति. आम्रम् इच्छति, सो अग्रे इकारः स्वरवर्णः, अतः तत्र मकारः एव भवति. आम्रं खादति इत्यत्र तु अनुस्वारः भवति, बिकास् देर् इस् अ फालोयिङ्ग् व्यञ्जन. सो यत्र कुत्रापि भवति, सो वेर् एवर् यु सी, यत्र रक्तवर्णेन चिह्नितम् अस्ति, सो तत्र अग्रे व्यञ्जनम् अस्ति इत्यतः अनुस्वारः अस्ति. सो केवलं पदं लिखामः चेत् मकारः. सो पाठमेकं पठति, सो अग्रे एकारः स्वरः, अतः अनुस्वारः न भवति. पठति पाठमेकं, सो अग्रे स्वरः अस्ति चेदपि न भवति. केवलं किमपि नास्ति, वाक्यस्य अन्ते अस्ति चेदपि मकारः एव. सो वि यूस् अनुस्वार ओन्ली वेन् देर् इस् अ कान्सोनेण्ट् फालोयिङ्ग् रैट्. सो सः नियमः सर्वदा स्मर्तव्यः, यतोहि बहुभिः बहुधा दोषः अत्र क्रियते लेखने. So it's a very, very common, one of the most common mistakes in writing Sanskrit is using anuswara indiscriminately. सो सर्वदा सः नियमः मनसि स्थापनीयः. अग्रे व्यञ्जनम् अस्ति चेदेव अनुस्वारः भवति, अन्यत्र अनुस्वारः न भवति. सो एकम् अभ्यासं कुर्मः. प्रश्नाः सन्ति वा अत्र?
अत्र कुत्र अनुस्वारः भवति इति वक्तव्यम्. सो वेरि सिम्पल् बट् श्रीराम फलम् आनयति अनुस्वारः नास्ति. फलं फलं पतति अनुस्वारः अस्ति. फलम् उपहरति फलं नास्ति. फलम् इच्छति नास्ति. फलं क्रीणाति अस्ति. फलं भुङ्के भुङ्क्ते अस्ति. फलमस्ति नास्ति. फलं तत्रस्ति अस्ति. फल फलमानयति इति उक्तं. सो अतः फलं पतति, फलं क्रीणाति, फलं भुङ्क्ते, फलं तत्र अस्ति. सो एतेषु अनुस्वारः भवति, अन्यत्र यत्र स्वरः अस्ति तत्र न भवति. धन्यवादः. सो अर्थः ज्ञायते. आनयति, पतति, उपहरति. उपहरति इस् ब्रिङ्ग्स् नियर् इत्यर्थः. उप इत्यस्य सामान्यतः समीपम् आनयति इत्येव अर्थः. इच्छति, क्रीणाति, भुङ्क्ते इत्यस्य खादति इत्यर्थः. सो अन्यानि पदानि ज्ञायन्ते. सो अग्रे गच्छामः. सो समानः अभ्यासः देवनाथन. वदामि अत्र अस्ति, अहम् अनुस्वारः अस्ति. चलामि अस्ति. उत्तिष्ठामि नास्ति. स्मरामि अस्ति. आगच्छामि नास्ति. पश्यामि अस्ति. शृणोमि अस्ति. इच्छामि, रुच्छामि, रुच्छामि, इच्छामि अत्र नास्ति. नास्ति ऋकारः स्वरः तत्र न भवति. सो अहं वदामि, अहं चलामि, अहं स्मरामि, अहं पश्यामि, अहं शृणोमि. सो एतेषु अनुस्वारः भवति. सो वदामि, चलामि, उत्तिष्ठामि, स्मरामि, ऋच्छामि इस् द ओन्लि रेर् वर्ड्. गच्छामि इत्यर्थः ऋच्छामि. सो शृणोमि इत्यत्र किमर्थं भवति? शकारः व्यञ्जनं. सो शृणोमि श इस् व्यञ्जनं. सो ऋकारस्य स्वरस्य रेफस्य कः भेदः? ऋ द इट्स् अगेन् ऋ इस् नाट् अ प्योर् स्वर. सो देर् इस् एन् अंश आफ् रेफ, बट् देर् इस् आल्सो द स्वर पोर्शन्. दट् इस् वै यु केन् इलाङ्गेट् इट्. व्यञ्जन केनाट् बि इलाङ्गेटेड्. सो ऋ इति अत्र कथ्यते, तत्र स्वरस्य अंशः अपि अस्ति, व्यञ्जनस्य अंशः अपि अस्ति. So rukara is not a pure swara, so it has a part of r and it has a swara portion. So rukara ha swara ha itkeva pariganyate. So idanim agrimaha abhyasaha. So shuddham athava ashuddham iti vaktavyam atra. यत् दीयते, यल्लिखितमस्ति, तत् शुद्धम् अथवा अशुद्धम् इति. स्वामिनाथन्. अशुद्धम्. सो ज्ञानम् इति अशुद्धं, बिकास् अत्र पदस्य अन्ते अस्ति इत्यतः मकारः एव लेखनीयः. सत्यं वद अशुद्धम्. अशुद्धम् सत्यम् इत्यत्र अनुस्वारः भवेत्. अग्रे व्यञ्जनम् अस्ति. धर्मं चर शुद्धं. धर्मं चर
सो अत्र शुद्धमस्ति अग्रे व्यञ्जनमस्ति इत्यतः अनुस्वारः अस्ति क्षीरमाणय शुद्धं शुद्धं तमेव अशुद्धम् अशुद्धं सो यु केन नॉट राइट तमेव बिकॉज देयर इज नो अनुस्वार यु विल नॉट गेट एन अनुस्वार एज देयर इज नो व्यंजन सो व्यंजनम नास्ति इत्यतः अनुस्वारः न भवति एनी अदर थिंग रॉन्ग ऑन द स्क्रीन अन्यत् किमपि अशुद्धम् अस्ति वा क्षीरं धर्मं सत्यं ज्ञानं नो अदर देन द वर्ड्स गिवन देयर The heading itself is wrong, isn't it? Ashuddham. It was deliberate. Ashuddham. So, Ashuddham iti lekhaniyam Ashuddham eva. So, you cannot write that Anuswara at the end of the sentence. Okay. So, anena gyatam iti bhavayami. Anuswara sandhihi padante vidyamanasya makarasya vyanjane परे अनुस्वारः भवति सः अनुस्वारसन्धि सो अग्रे काव्यांशान् प्रति गच्छामः भगवद्गीतायाः श्लोकाः सो स्वघोषोधार्तराष्ट्राणां हृदयानि व्यधारयत् नभश्च पृथिवीं चैव तुमुलो व्यनुनादयन् सो पूर्वं किं जातम् भीष्मः शङ्खनादं कृतवान् तस्य सञ्जनयन् हर्षं कुरुवृद्धः पितामहः सिंहनादं विनद्योच्चैः शङ्खं दध्मौ प्रतापवान् इति ततः माधवः पाण्डवश्चैव दिव्यौ शङ्खौ प्रदध्मतुः सो कृष्णार्जुनौ अपि शङ्खनादं कृतवन्तौ ताभ्यां सह अन्येऽपि पाण्डवाः तत्र भगवद्गीतायाम् अन्यश्लोकाः सन्ति सो अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलसहदेवश्च सुघोषमणिपुष्पकौ सो अन्येषां पाण्डवानां शङ्खानां नामानि दीयन्ते ततः काश्यश्च परमेश्वासः शिखण्डी च महारथः सो अन्ये सर्वे ये ये वीराः सन्ति ते सर्वेपि युगपत् समानकाले शङ्खान् वादयन्ति सघोषः इति अग्रिमः श्लोकः आरभ्यते सो ये वक्तुमिच्छन्ति कृपया हस्तमुन्नयन्तु अविनाश वैद्य पदच्छेद स सः घोषः धृतराष्ट्राणां धार्तराष्ट्राणां हृदयानि व्यधारयत नभः च पृथिवीं च एव तुमुलः व्यनुनादयन् परच्छेद संधि स घोष देर इज अ संधि दैट्स व्हाई दैट विसर्ग इज लोप संधि सो विसर्ग इज लोप देन घोष धृतराष्ट्रान संधि देर इज अ अनुस्वार चेंज टू ओ नॉट विसर्ग यस विसर्ग विसर्ग चेंज टू ओ घोष धृतराष्ट्र देन वेदारत पृथ्वी चैव पृथ्वी नभश्च नभश्च नभ प्लस च नभस अनुसु नभस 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 प्लस च दैट बिकम नभश्च देन पृथ्वीं चैव च च एव दैट इट बिकम चैव सो च एव वृद्धि संधिः वृद्धि संधि इत्यत्र कः सन्धिः आदौ नभस् अण्ड् च
navas and cha. So this is a jastva sandhi. Shchutva sandhi. Navas. Shakara. Shchutva sandhi. Sorry. So shchutva sandhi. Satyam. And of then, course, dharta rashtranam prithivim ubhayatra anuswara sandhi. राष्ट्राणाम एंड पृथ्वी हृदयानि इत्यत्र व्यञ्जनम् अस्ति च इत्यत्र व्यञ्जनम् अतः अनुस्वारः अस्ति सन्धि यस् ओके सम वाक्य विश्लेषणम् क्रियापद क्रियापद इज व्यदारयत सम्यक् एंड देन वेनुनादन इज आल्सो अ क्रियापद दैट आई गॉट डाउट हियर वेनुनादयन Kridanta, so it is not the main, it is the subsidiary, apradhanam kriyapada. Prathama vibhakti is sa, cha, ghoshaha and tumulaha. Dvitiya vibhakti, urdhayani, nabha, nabha is a dvitiya vibhakti or is a prathama vibhakti, nabha. Dvitiya, dvitiya, nabhaha prithivima, ubhayam api dvitiya vibhakti. Prithvim is it. Prithvim, I know Prithvim is Dvitiya, but Nabha, I got doubt there. Dvitiya. Dvitiya. Then Srashti Vibhakti, Dhritarashtranam. Dhartha Rashtranam. Dhartha Rashtranam is Srashti. Avyaya Cha Eva. Then Vedarayata is the Kriyapada, which is Akhandayata. Samyak. Then ka vadarayata, ghosha vadarayata. Samyak. Kidrusha ghosha, sa ghosha. Kidrusha ghosha, tumula ghosha. Samyak. So punah kidrusha, tumulaha. Saha, tumulaha, ghoshaha, vadarayata. Okay, then this venunadayana, is it a kridush ghosha venunadayana? Kidrushaha or kinkurvan. You can ask it either way. ఘోష వెనునాదయన ఘోష కాని వెనునాదయన నభశ్చ పృథ్వీ సత్యం సో కిం వెనునాదయన్ నభః పృథివీం చ వెనునాదయన్ పృథివీం చ కాని వదనాయం హృదయాని కాని వదారయత్ హృదయాని వదారయత్ హృదయాని కేషాం హృదయాని ధార్త రాష్ట్రాం धातराष्ट्राणाम उदयान सम्यक् अव्यय चणेव सो अन्वय इज स तुमुल घोषः नभ च पृथ्वीम च एव वेनुनादयन धृतराष्ट्राणाम हृदयानि व्यदारथ व्यदारयत् सम्यक् व्यदारयत् तात्पर्य आई जस्ट पुट सम अल्टरनेटिव वर्ड्स स घोरम घोरः नाद आकाशम भूमिम प्रतिध्वनयन धृतराष्ट्रम मनासि कौरवाणा अखंडयत सम्यक् उत्तमम् बहु उत्तमम् देन व्याकरण अंश व्यदारयत धातु इज इट अ ध्रु धातु ప్రథమ పురుష బహువచన వ్యదారయత్ ఇస్ ఏకవచన ఘోష వ్యదారయత్ ప్రథమ పురుష ఏకవచనం స తకారాంత సర్వ సర్వనామ పుల్లింగ ప్రథమ విభక్తి ఏకవచనం వాట్ ఇస్ ద అంత తకారాంత తద్ లకారాంత శబ్ద తద్ నాట్ తత ద ఒరిజినల్ వర్డ్ ద ప్రాతిపదికం ఇస్ తద్ దకారాంత దకారాంత దెన్ తుములః అకారాంత పుల్లింగ ప్రథమ విభక్తి ఏకవచనం ఘోషః అకారాంత పుల్లింగ ప్రథమ విభక్తి ఏకవచనం హృదయాని అకారాంత పుల్లింగ ద్వితీయ
This is nakaranta napusakalinga. Akaranta napumsakalinga. Hridayani, like phalam phale phalani. Yes. Napusakalinga bahuvachana. Dutiya vibhakti bahuvachana. Then prithivimam, prithvim. Ikaranta strilinga. Ikaranta strilinga dutiya vibhakti ekavachanam. Nabhas sakaranta sakaranta napusapalingam dutiya vibhakti bahuvachana ekavachana sorry ekavachana dhrutarashtranam dhartra rashtranam akaranta pullinga shashti vibhakti bahuvachana venunadayana takarant pullinga prathama vibhakti ekvachanam samyak cha avyaya eva avyaya uttam bahu uttam so saghoshah saha tumulah ghoshah so tumulah kolahala janakah so tumula is there is a similar word in English tumultuous noise so it means where many varied noises are made at the same time so sarve shankham vadayanti samana kale it's not a synchronized sound sarve pe vadayanti bhinnaha shabdaah ekakale yada bhavanti tada tumulah kolahalah ityuchyate ghoshah nadah the sound so saha tumulah ghoshah dhartarashtranam hridayani vyadarayat so vyadarayat abhinat so it rent or split so it was so terrifying that the hearts of dhartarashtra dhartarashtranam dhartarashtrah dhritarashtrasya putrah dhartarashtrah so kauravanam duryodhanadinam hridayani so hridayam manasani vyadarayat so akhandayat athava abhinat so it broke the hearts of dhartarashtras iti vakyam tatra ghoshasya itopi ekam visheshanam asti vyanunadayan anunadayati so vyanunadayati itasya pratidhvanayati ityarthah so he used a very good word so it is to make the earth and the skies echo with it so it is filling the earth and the sky with its noise so that it keeps echoing so nabhaha aakasham bhumim cha vyanunadayan pratidhvanayan saha tumulah ghoshah dhartarashtranam hridayani vyadarayat so nabhaha iti shabdasya etat nabhas iti sakarantah napumsakalingah shabdah yatha manas shabdah manah manasi manamsi एवं नभः नभसी नभांसि इति भवति द्वितीया विभक्तौ अत्र पृथ्वीं नभश्च उभयत्रापि द्वितीया विभक्तिः अत्र प्र अर्थः पृष्टः इदानीं स्पष्टः स्यात् व्यदारयत् अभिनत् इत्यर्थः तुमुलः कोलाहल रूपः vyanunadayan pratidhvanayan so atra khandaha is split and akhanda is unified tat satyam yadatu namapada rupena uchyate khandaha bhinnaha akhandaha na bhinnaha iti kintu atra yada akhandayat iti kriya pada rupena uchyate so the a there is like apathat the langlakara suchakah akarah natu nanya यथा पठति अपठत् खण्डयति अखण्डयति इति भवति सो देर् इट् मीन्स् टु ब्रेक् अन्यः प्रश्नः अस्ति वा राज् आचार्य प्रश्नः अस्ति या ऐ जस्ट् हव् अ क्वश्चन् आन् व्यदारयत्
I got this as we and we as upasarga and dar as churadigana parasmepadi dhatu lang lakara. Is that incorrect? Not dar, it should be dari, as in it is a dr dhatu, which is it is nijanta, not churadi, but it is a nijanta, that is the causal this one. Causal form. Yeah, so it is nich. So the nich will be dari. So vi iti upasargaha, dar iti dari iti dhatuhu. The even if you go further, it will be dru dhatu nijanta tasya langlakaraha prathama purushaha ekavachana. So dru dhatu belongs to which gana? I think it is drunati. It should be ninth gana. Ninth. So it's like, you know. So thank if the churadi also might have, there are many dhatus which are repeated in the churadi gana in the same meaning. So if there is an original dar dhatu in the churadi gana, we could also use that. So I'll, one moment, I'll just check. So drunoti, dru himsayam. So there is no dara, it is the fifth gana, dru dhatu. Okay. The fifth gana and the nijanta of it. Okay, thank you. Thank you so much. Anya prashna santiva? Any other questions? So vyada, vyanunadayan, subantamva, tingantamva, subantameva. So vyanunadayan is not a tinganta form. It is not like apathanna. So it is like pathanna. Pathanna pathantau pathantaha. So vyanunadayan, vyanunadayantau, vyanunadayantaha. So anunadayati, vi anu iti upasargadvayam. Nadu dhatuhu nijantaha. So tatsmat shatru pratyayaha. So shatru pratyayantaha venunadayat iti pratipadikam tasya prathama vibhaktau ekavachanam. Yatha patan patantau patantaha athava kurvan kurvantau kurvantaha evam venunadayan. Making the earth and the sky echo, that sound rent the hearts of the dhartarashtras. Okay. Agre gachamaha. Agrima shlokam chupu. Atha vyavasthitan drishtva dhartarashtran kapidhvaja pravritte shastra sampate dhanurudyamya pandavaha. Tatah kim bhavati iti kathayati. So ye vaktum icchanti hastamunnayanta. Pada vibhagaha atha vyavasthitan drishtva dhartarashtran kapit vajah pravritte shastra sampade dhanuruddamya danuhu udyamya pandavah rishikesham tada vakyam idam vakyam ah mahipate. So atra sandhihi asti danuhu udyamya visarga sandhi. Vakya visleshnam kriyapadam aha sambodhana prathama vibhakti mahipate prathama vibhakti kapitvajah pandavah dvitiya vibhakti danuhu vyavasthitan rishikesham dhartarashtran idam vakyam. Saptami vibhakti pravritte shastra sampate.
अव्ययम् अथ दृष्ट्वा उद्यम्य तदा सम्यक् उत्तमम् आकाङ्क्षक्रमणे क्रियापदम् आह दट् इस् उक्तवान् आर् अब्रवीत् कः आह पाण्डवः दट् इस् अर्जुनः कीदृशः पाण्डवः कपिध्वजः किं कृत्वा आह उद्यम्य किम् उद्यम्य धनुः पुनः किं कृत्वा आह दृष्ट्वा कान् दृष्ट्वा आह धार्तराष्ट्रान् कीदृशान् धार्तराष्ट्रान् व्यवस्थितान् कदा आह प्रवृत्ते तदा कस्मिन् प्रवृत्ते शस्त्रसम्पादे कम् आह ऋषिकेशं श्रीकृष्णं किम् आह इदं वाक्यं तात्पर्य सञ्जयः धार्तराष्ट्रम् इति उक्तवान् हे राजन् हे राजन् राष्ट्रः धार्तराष्ट्रः भेदः अस्ति धृतराष्ट्रः सः राजा धार्तराष्ट्रः इत्युक्ते तस्य पुत्राः कौरवाः अतः सञ्जयः धृतराष्ट्रम् उक्तवान् धृतराष्ट्रम् उक्तवान् हे राजन् पाण्डवानां धार्तराष्ट्राणां च व्यूहरचना सम्पन्ना अस्ति शस्त्राणां प्रहारः सद्य एव आरभ्यते अतः कपिध्वजः अर्जुनः युद्धनिमित्तं स्थितः धार्तराष्ट्रस्य सैन्यं दृष्ट्वा शस्त्रप्रयोगात् पूर्वं सार्धम् उद्यम्य श्रीकृष्णम् इति अब्रवीत् शापम् उद्यम्य साङ्ग इति शापार्थे अस्ति किन्तु सः विष्णोः धनुः विशिष्य शाङ्गम् गदाधरः वनमाली गदीशाङ्गी सो इट् इस् यूस्ड् स्पेसिफिकलि टु विष्णु अतः चापम् उन्नीय चापम् ओके व्याकरणांशः अथ अव्ययं व्यवस्थितान् अकारान्तपुल्लिङ्ग द्वितीया विभक्ति एकवचनं दृष्ट्वा दृष्ट् धातु त्वान्तम् धार्तराष्ट्रान् अकारान्तपुल्लिङ्ग द्वितीया विभक्ति एकवचनं कपिध्वजः अकारान्तपुल्लिङ्ग प्रथमा विभक्ति एकवचनं प्रवृत्ते अकारान्तपुल्लिङ्ग सप्तमी विभक्ति एकवचनं शस्त्रसम्पाते अकारान्तपुल्लिङ्ग सप्तमी विभक्ति एकवचनं धनुः सकारान्त नपुंसकलिङ्गः द्वितीया विभक्ति एकवचनं उद्यम्य अव्ययं सो पाण्डवः अकारान्तपुल्लिङ्ग प्रथमा विभक्ति एकवचनं ऋषिकेशम् अकारान्तपुल्लिङ्ग द्वितीया विभक्ति एकवचनं तदा अव्ययं वाक्यम् अकारान्त नपुंसकलिङ्गः द्वितीया विभक्ति एकवचनं इदं मकारान्त नपुंसकलिङ्ग इदं शब्दः द्वितीया विभक्ति एकवचनं आह इस् इट् ब्रू धातु लिट् लकार लट् लकारः एव सामान्यतः आह इति ओके लट् लकारः प्रथमपुरुषः एकवचनं महीपते इकारान्त पुल्लिङ्गः सम्बोधनप्रथमाविभक्ति महीपति सम्बोधनप्रथमा ओके सेनयोः उभयोः मध्ये न तत्र पश्यामः अग्रे
सो धन्यवादः. सो महीपते इति संबोधनं. हे राजन्. सो कपिध्वजः पाण्डवः. कपिध्वजः ध्वजः पताक. सो हनुमत् पताकः. He who has a kapi in his dhvaja. So Hanumat Patakaha Pandavaha Arjunaha Tada Tasmin Samaye Hrishikesham Krishnam Idam Vakyam Aha Evam Prakarena Agre Yaduchyate Evam Uktavan Athava Abravit. So King Kritva Uktavan Dhartarashtran Vyavasthitan Drishtva. Dhartarashtran Kauravan Vyavasthitan व्यूहरूपेण सिद्धान् दृष्ट्वा अवलोक्य अर्जुनः उक्तवान्. पुनः किं कृत्वा उक्तवान्? धनुः उद्यम्य. सो स्वस्य चापम् उन्नीय उक्तवान्. सो कदा? तदा शस्त्रसम्पाते प्रवृत्ते. सो शस्त्रप्रहारे आरभ्यमाणे. सो वेन् द आफ्टर् द शङ्खनाद इट् इण्डिकेट्स् द बिगिनिङ्ग् आफ् वार्. सो वेन् द exchange of weapons was just beginning ityartha. So tada atha tadanantaram shankha ghosha anantaram tada shastra sampate pravritte. So shastra prahare athava ayudhanam prahare arabhyamane kapidhvajaha pandavaha hanumat patakaha arjunaha vyavasthitan dhartarashtran drishtva. So युद्धार्थं सिद्धान् कौरवान् वीक्ष्य अवलोक्य धनुः उद्यम्य स्वस्य चापम् उन्नीय हृषीकेशम् इदं वाक्यम् आह स्वस्य सारथिं कृष्णं प्रति एवं प्रकारेण उक्तवान् इति अर्थः. ओके. सो अत्र केऽपि प्रश्नाः सन्ति वा? एनी क्वेश्चन्स् इन् एनी वर्ड्स्? द व्याकरणांश शुड् बि क्लियर्. सो आह इति ब्रू धातुः. ब्रवीति सो इट् लुक्स् लैक् लिट् लकार. इट्स् व्याकरणविशेष. वदति ब्रवीति इत्यर्थे एव आह इति भवति. सो लट् लकारे प्रथमपुरुषे एकवचनम्. ओके. सो वाट् अदर् स्पेशल् वर्ड्स्? दृष्ट्वा इति क्त्वान्तम् अव्ययम्. धनुः सकारान्तः नपुंसकलिङ्गः द्वितीया विभक्तौ एकवचनं. धनुः धनुषी धनूंषि. धनुः धनुषी धनूंषि. उद्यम्य इति ल्यबन्तम् अव्ययम्. उद् उपसर्गः यमधातुः ल्यप् प्रत्ययः. सो ल्यबन्तम् अव्ययम्. शस्त्रसम्पाते प्रवृत्ते इति सति सप्तमी प्रयोगः. सो इट् इस् अ कैण्ड् आफ् प्रयोग विच् वि काल् सति सप्तमी. यदा कार्यद्वयम् उच्यते. सो यथा सूर्ये उदिते अहं जागृतः. सो ऐ गाट् अप् वेन् द सन् रोस्. सो सूर्ये उदिते. सो वेन् द सन् हेड् आल्रेडि रिसन् इत्यर्थः. सो तादृशः प्रयोगः शस्त्रसम्पाते प्रवृत्ते. सो शस्त्रसम्पाते प्रवृत्ते यु केन् यूस् एनिथिङ्ग् एल्स् विच् हेपन्ड्. कथं वाक्ये प्रयोगः इति केनचित् पृष्टम्. सो शस्त्रसम्पाते इति सप्तमी विभक्तिः. सो शस्त्रसम्पातः भवति अधुना अथवा महाभारतयुद्धे महान् शस्त्रसम्पातः आसीत् इत्यादि. सो द सप्तमी प्रयोग इस् एस्पेशलि सति सप्तमी. सो ल्यवन्तं क्त्वान्तं च सर्वदा अव्ययं भवति वा इति अपरः प्रश्नः. आम्. सो ल्यवन्ताव्ययं क्त्वान्ताव्ययमेव. सो द मोमेण्ट् द धातु गेट्स् ल्यप् आर् त्वा इट् बिकम्स् एन् अव्यय. सो एनी अदर् क्वश्चन्स् अस्मिन् श्लोके? स्पष्टं वा? सो अत्र अग्रिमस्य श्लोकस्य अर्धभागः अपि अत्र दृष्टः. सो अग्रे वस्तुतः एतत् अग्रिमश्लोकेन सह पठितुं शक्यते, किन्तु अत्र कुर्मः. सो सेनयोरुभयोर्मध्ये रथं स्थापय मेच्युत. किम् आह? अर्जुनः इदं वाक्यम् आह. किम् आह इति अत्र उच्यते. शर्मा महोदय. पदच्छेदः
सेनयोः उभयोः मध्ये रथं स्थापय मेच्युत उभयोर्मध्ये विसर्गसन्धिः अस्ति. वाक्यविश्लेषणं क्रियापदं मेच्युत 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 इत्यत्र मे अच्युत पूर्वरूपसन्धिः. पूर्वरूपसन्धिः मे अच्युत मेच्युत पूर्वरूपसन्धिः. पूर्वरूपसन्धिः वाक्यविश्लेषणं क्रियापदं स्थापय सम्बोधनप्रथमा विभक्ति अच्युत द्वितीया विभक्तिरथं षष्ठी विभक्ति सेनयोः उभयोः मे सप्तमी विभक्ति मध्ये अन्वयः अच्युत हे अच्युत कृष्ण स्थापय तिष्ठतु स्थापयतु स्थाधातोः कः कः स्थापय त्वम् अध्याहार्यं कं स्थापय रथं स्थापय कस्मिन् रथं मे मम रथं कुत्र स्थापय मध्ये स्थापय येषां मध्ये सेनयोः उभयोः मध्ये व्याकरणांशाः स्थापय ष्ठाधातुः भ्वादिगणः परस्मैपदी अनिट् णिच् लोट्लकारः मध्यमपुरुषः एकवचनम् अच्युत अकारान्तः पुल्लिङ्गः सम्बोधनप्रथमाविभक्तिः एकवचनं रथम् अकारान्तः पुल्लिङ्गः द्वितीया विभक्तिः एकवचनं सेनयोः अकारान्तः स्त्रीलिङ्गः आकारान्तः स्त्रीलिङ्गः षष्ठीविभक्तिः द्विवचनं उभयोः अकारान्तः सर्वनामः षष्ठीविभक्तिः द्विवचनं मे दकारान्तः सर्वनामः षष्ठीविभक्तिः एकवचनं मध्ये अकारान्तः पुल्लिङ्गः सप्तमी विभक्तिः एकवचनं मध्यः मध्यं सम्यक्. सो हे अच्युत हे कृष्ण मे रथं मम रथं स्थापय कुत्र स्थापय उभयोः सेनयोः मध्ये उभयोः द्वयोः सेनयोः चम्भोः मध्ये मध्यभागे इति अर्जुनः कृष्णं कथयति. ओके सो सेना उभे सो आकारान्तस्त्रीलिङ्गः सेना शब्दः षष्ठीद्विवचनम् एवमेव उभा इति आकारान्तः उभशब्दः नित्यं द्विवचनान्तः उभौ इति पुल्लिङ्गे उभे इति स्त्रीलिङ्गे इट् मीन्स् बोत् अण्ड् इट् इस् आल्वेस् द्विवचन षष्ठीविभक्तिः द्विवचनं सो स्थाधातोः णिजन्तात् लोट्लकारः सो तिष्ठ स्थापय सो तिष्ठति स्थापयति टु मेक् इट् स्टाण्ड् इत्यर्थः सो णिजन्तात् लोट्लकारे मध्यमपुरुषे एकवचनं मे मम मे सो अस्मद् शब्दस्य षष्ठीविभक्तौ एकवचनं मे मम रथम्. ओके सो सेनयोः उभयोः सप्तमी विभक्तिः भवितुम् अर्हति सप्तमी विभक्त्यामपि समानं रूपं किन्तु मध्ये इत्यस्ति सो मम तव च मध्ये सो यदा मध्यशब्दः भवति कस्य मध्ये इत्येव प्रश्नः सो सेनयोः मध्ये सो इन् बिट्वीन् द सैन्यस् अतः अत्र षष्ठी विभक्तिः एव. पूर्वत्र महीपते इति कस्य सम्बोधनम् इति धृतराष्ट्रस्य सम्बोधनं सो संजय इस् टेलिङ्ग् धृतराष्ट्र आल् दिस् गीता इट् स्टार्ट्स् वित् संजय उवाच
सो संजयः धृतराष्ट्रं वदति महीपते इति राजन् इति संजयेन धृतराष्ट्रस्य संबोधनम् सो अत्र अर्जुनः कृष्णं कथयति इति उक्तम् अर्जुन उवाच किम् उवाच सेनयोरुभयोर्मध्ये रथं स्थापय मेच्युत सो अन्य प्रश्नाः सन्ति वा स्पष्टम् एतेषु श्लोकेषु सो अग्रिमवर्गे सो अग्रे केषाञ्चन श्लोकानाम् अध्ययनं कुर्मः सो अग्रे अर्जुनः पुनः कथयति सो सेनयोरुभयोर्मध्ये रथं स्थापयमेच्युत यावदेतान् निरीक्षेऽहं योद्धुकामान् अवस्थितान् कैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे योत्स्यमानान् अवेक्षेऽहं य एतेऽत्र समागताः धार्तराष्ट्रस्य दुर्बुद्धेर्युद्धे प्रियचिकीर्षवः एवमुक्तो हृषीकेशो गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम् उवाच पार्थ पश्यैतान् समवेतान् कुरूनिति प्लीज़् रिमेम्बर् अत्र यद्दीयते तत् भगवद्गीतायाः पूर्णः अंशः न पूर्णः श्लोकः अपि न स्यात् सो वाट् ऐ एम् टेकिङ्ग् इस् प्योर्लि वाट् इस् इन् द शिक्षा टेक्स्ट् बुक् तत्र मध्ये मध्ये काश्चन पङ्क्तयः न सन्ति इट् इस् अ सेलेक्षन्स् फ्रम् द गीता एण्ड् नाट् द भगवद्गीता इट् सेल्फ् सो कदाचित् पूर्णः श्लोकः न भवति मध्ये कदाचित् एका पङ्क्तिः न भवति यथा अत्र सेनयोर् एवमुक्तो हृषीकेशो गुडाकेशेन भारत सेनयोर्भयोर्मध्ये स्थापयित्वा रथोत्तमं भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षिताम् उवाच पार्थ पश्यैतान् समवेतान् कुरूनिति इति अस्ति मूले अत्र एकां पङ्क्तिं त्यक्तवन्तः यथा अस्ति तथैव अन्वयः कर्तुं शक्यते सो दे वुड् नाट् हाव् राण्डम्ली taken it away so whatever is given still makes sense so atah evam dattam asti tattu disclaimer rupena uchyate sarvam nasti bhagavad gitayah mule yad asti tat sarvam api atra nasti so idani itopi dashanimeshah santi atah ekam prahelikam ekam nyayam cha pashyamah so prayena neecha lokasya कः करोतीह गर्वताम् आदौ वर्णद्वयं दत्त्वा ब्रूहि के वनवासिनः इति काचित् प्रहेलिका अत्र पदद्वयम् अन्वेष्टव्यं प्रश्नद्वयमस्ति कः करोति किं करोति कः गर्वतां करोति अहङ्कारं जनयति कस्य अहङ्कारं जनयति नीचलोकस्य ये अधमाः तेषां कः गर्वतां करोति इति प्रथमः प्रश्नः प्रहेलिकायां सो सो प्रथमं पदम् एकमेव अक्षरमस्ति सो क सः नीचलोकस्य गर्वतां करोति तस्य पदस्य आदौ वर्णद्वयं दत्त्वा सो इफ् यु अस्यूम् द आन्सर् टु द फस्ट् क्वश्चन् इस् जेड् सो ततः एक्स् वै इति वर्णद्वयं दत्त्वा तस्मात् पूर्णं वर्णद्वयं दत्त्वा ब्रूहि वद के वनवासिनः सो पदद्वयम् अन्वेष्टव्यं प्रथमस्य पदस्य अर्थः यः नीचलोकस्य गर्वतां करोति सः द्वितीयस्य पदस्य अर्थः वनवासिनः इति सो तादृशं किं पदद्वयम् इति वक्तव्यम् सो एकः प्रसिद्धः श्लोकः अस्ति विद्या विवादाय धनं मदाय शक्तिः परेषां परिपीडनाय खलस्य साधोर्विपरीतमेतत् ज्ञानाय दानाय च रक्षणाय सो खलस्य यः ये नीचाः तेषां विद्या विवादाय भवति सो यत्किमपि किञ्चित् अधीतं चेत् किमर्थं तस्य उपयोगं कुर्वन्ति विवादाय अन्यैः सह वादं कर्तुमेव उपयोगं कुर्वन्ति धनं मदाय धनम् अस्ति चेत् अहङ्कारं जनयति शक्तिः परेषां परिपीडनाय तेषां बलं भवति चेत् अन्येषां पीडा भवति कस्य खलस्य साधोः विपरीतमेतत् किन्तु सज्जनानाम् एतत् त्रयमपि विद्या ज्ञानाय सो एनी लर्निङ्ग् विल् नीड् टु नालेज् धनं
दानाय सो धनम अस्ति चेत् दानाय उपयुञ्जते शक्तिः रक्षणाय एंड शक्ति विल बी यूज्ड फॉर प्रोटेक्टिंग अदर्स नॉट फॉर टॉर्मेंटिंग अदर्स इति प्रसिद्धं सुभाषितं सो कः गर्वतां करोति धनम् सो धनमेव नीचलोकस्य गर्वतां करोति किन्तु अत्र किं पदं धनम् इत्येव उत्तरं न सो देर इज अ सिनोनिम ऑफ धन विच इज यूज्ड हियर सो धनम् इत्यस्य अमरकोशे पश्यामः चेत् बहूनि पदानि सन्ति द्रव्यं वित्तं स्वापतेयं रिक्तं रिक्तं धनं वसु हिरण्यं द्रविणं द्युम्नम् अर्थ रै विभवाः अपि सो एते सर्वेपि शब्दाः धनार्थकाः सो द अमरकोश इज अ कोश विच गिव्स पर्यायपदास् सो एकस्य पदस्य एतावन्ति पर्यायपदानि सन्ति रैट् सो धनम् इत्यस्ति कदाचित् श्लोकं पश्यामः पर्यायपदं लेखनीयं कथं लिखामः द बेस्ट् सोर्स् फार् गेटिङ्ग् पर्यायपदस् इस् अमरकोश ओके सो पश्यन्तु इदानीं धनम् इत्यस्य एतावन्ति पदानि लब्धानि इफ् यु जस्ट् रीड् इट् सो धनम् इत्यस्य कुत्रापि लेखनीयम् द्रव्यं वित्तं रिक्तं द्रविणं सो एवं बहूनि पदानि उपयोक्तुं शक्यन्ते सो दट् इस् वन् सो तत्र एकं पदमस्ति रै शब्दः रै शब्दं केऽपि जानन्ति वा विशिष्टशब्दः ऐकारान्तः रै शब्दः तस्य रूपाणि ज्ञायन्ते वा एनिबडि नोस् द फार्म्स् आफ् रै रै शब्दस्य रूपम् नन्दकुमार् महोदय रै रायौ रायः रयाराधन प्रथमाविभक्तौ किं भवति रै न भवति प्रथमाविभक्तौ एकवचनौ रायः राह रायौ रायः सो राह इति भवति सो एतानि रूपाणि सो राह रायौ रायः हेराः हेरायौ हेरायः रायं रायौ रायः सो एवं रूपाणि भवन्ति सो तत्र प्रथमाविभक्तौ एकवचने राः इति रूपं सो राः इत्यस्य कः अर्थः धनम् इत्यर्थः सो अस्याः प्रहेलिकायाः प्रथमम् उत्तरं तत् धनं प्रायेण नीचलोकस्य कः गर्वतां करोति राः इति उत्तरम् we need to use that because tatra prathamaha prashnaha ekavachane asti dvitiyaha prashnaha bahuvachane asti right so for both we need the same thing so rah iti ekavachana shabdah ateva idam uttaram siddhyati so dvitiyaha prashnaha kaha ke vanavasinah so rah ityasya purvam varna dvayam yojaniyam Any guesses? Shobha. Vanaraha. Vanaraha. Yeah, that is also quite possible. So we could probably take that as an answer. So though that is not the answer intended. Vanavasinaha manushyaha ityarthe atra prishtam asti. Ramya? Ramnath, Shabari Shabara Shabaraha Tadrasham. Shabaraha, Samyak. Amamam Tadeva. So Shabari, I would have given that as a clue if nobody solved it. But anyway, so Shabaraha. ये वने वसन्ति तेषां ट्रैबल् पीपल् अथवा अरण्यवासिनः जनाः शबराः इति कथ्यन्ते सो अत एव सा शबरी सो वनवासिनी महिला सो शबराः सो राः शबराः सो राः इति एकवचनं शबराः इति तु बहुवचनं सो राः इत्यत्र पूर्वं वर्णद्वयं दत्त्वा शबराः इति भवति सो प्रायेण इत्यस्य कः अर्थः
सामान्यतः मोस्टली इत्यर्थः सामान्यतः नीचलोकस्य कः गर्वतां करोति धनम् इति अन्यदपि स्यात् कदाचित् सामान्यतः यद्भवति इत्यर्थः सो इयं प्रहेलिका वृद्धकुमारी वाक्यन्यायः इति कश्चन न्यायः अस्ति एषा कथा वस्तुतः बालानां कृते उच्यते सर्वैः एका वृद्धकुमारी वृद्धकुमारी आसीत् अर्थात् तस्याः विवाहः न जातः सा वृद्धा अभूत् कदाचित् इन्द्रः तस्याः पुरतः आगत्य सः वरं पृच्छतु ददामि इति उक्तवान् एकमेव वरं सो सा तपश्चरति तदा इन्द्रः प्रत्यक्षः भवति एकं वरं किमपि पृच्छामि तद् एकं वरं पृच्छतु इति कथयति सा चिन्तयति सा बहून् इच्छति कथं बहूनाम् अर्थानां साधनम् एकेन वरेण कर्तुं शक्यते इति सा चिन्तयति अनन्तरं सा वरं पृच्छति किं पृच्छति मम पौत्रान् स्वर्णपात्रे क्षीरं पिबतः द्रष्टुमिच्छामि एकमेव वरं किम् ऐ वुड् लैक् टु सी मै ग्राण्ड् चिल्ड्रन् ड्रिङ्किङ्ग् मिल्क् फ्रम् अ गोल्डन् बौल् रैट् सो मम पौत्राः स्वर्णपात्रे क्षीरं पिबन्ति एतद् द्रष्टुम् अहम् इच्छामि इति एकमेव पृष्टवती किन्तु तेन किं किं सिद्धं सा इदानीं वस्तुतः वृद्धा अस्ति किन्तु यदि पुत्राः भवेयुः ततः पौत्राः तर्हि अस्याः यौवनं भवेत् पौत्राणाम् उत्पत्तिपर्यन्तम् एषा जीवति इति चेत् दीर्घायुः भवेत् पुत्राः पौत्राः एवं रूपेण वंशस्य वृद्धिः भवेत् स्वर्णपात्रे क्षीरपानार्थम् ऐश्वर्यमपि प्राप्येत सो एतत् सर्वमपि अस्ति चेदेव एतं वरः सिद्ध्यति अतः एतत् सर्वमपि एकेन वाक्येन साधितवती सो एतादृशं यथा आङ्ग्लभाषायां मेनि बर्ड्स् सामान्यतः टू बर्ड्स् वित् अ सिङ्गल् स्टोन् इति उच्यते एतत्तु मल्टिपल् सो यदा एकेन बहुधा कार्यसिद्धिः भवति तत्र वृद्धकुमारी वाक्यन्यायः इति उपयुज्यते यथा वृद्धकुमार्याः एकेन वाक्येन बहूनां प्रयोजनानां सिद्धिः आसीत् तथा इत्यर्थः सो अनेन अद्यतन तत् समापयामः अद्य वयं सन्धिः जष्ट्व श्चुत्व श्रुत्वसन्धीनाम् अभ्यासं कृतवन्तः अनुस्वारसन्धेः नियमं ज्ञातवन्तः व्यञ्जने परे मकारस्य अनुस्वारः भवति भगवद्गीतायाः श्लोकान् दृष्टवन्तः एका प्रहेलिका एकः लौकिकन्यायश्च दृष्टः अग्रिमसप्ताहे समानसमये मिलामः प्रश्नाः सन्ति चेत् पृच्छन्तु अहं मङ्गलम् आचरामि येन ये जिगमिषन्ति ते गन्तुम् अर्हन्ति प्रश्नाः सन्ति चेत् पृच्छन्तु अनन्तरं गुरुरेव गतिर्गुरुमेव भजे गुरुणैव सह अस्मि नमो गुरवे न गुरोः परमं शिशुरस्मि गुरोर्मतिरस्ति गुरौ मम पाहि गुरो अमरकोशस्य विषये प्रकाशनं सूचयतु क्रेतुमिच्छामि इति केनचित् उक्तम् अमरकोशस्य बहूनि प्रकाशनानि सन्ति केवलं मूलम् अपेक्ष्यते चेत् तदपि लभ्यते सो अर्थः सार्थः अमरकोशः एव उपयोगी भवति बिकास् यु विल् नीड् टु नो द मीनिङ्ग्स् बहवः सन्ति एक्चुलि इट्स् डिफिकल्ट् टु पायिण्ट् टु दिस् वन् Okay, so in all regional languages and in English, you will get the things of Amarakosha. But for me, I would suggest you use, I mean, much easier to use is online Amarakosha. Okay, idanim tatra search facility sarvam idanim yatha aham idanim darshayami tatra stardict iti bhavati yatha idanim dhanam iti dadmaha. So if we just give the word dhana, one second.
golden deck has crashed. Esha Dineshu, there is a very good online searchable this thing of Amarakosha. Yatha Idanim Dhana Iti Dadmaha. So there are other this one. So Amarakosha. So you get Dhana Shabdaha. I think you can all see my screen still. So Atra Pashyantu Dhana Linga Nirdeshaha Kriyate. Tatra Samanarthakani Kani Kani Padani Santi Iti. विचित्य यच्छन्ति द्रव्य वित्त स्वापतेय इति अमरकोशस्य मूलपंक्तिः अपि दीयते द्रव्यं वित्तं स्वापतेयं रिक्थं रिक्थं धनं वसु. ओके, सो दिस इज वन ऑफ द ईजीएस्ट वेज टू यूज अमरकोश. ओके, सो अस्य उपयोगः कथं कर्तव्यः. सो समथिंग विच आई हैव बीन वांटिंग टू टेल. सो देयर इज अ साइट कॉल्ड Upasana, okay, Stardict. If you go to that site, so this is the link, upasana.com/pages/stardict iti, this one. So tatra samskritasya bahavaha koshaha santi. So you have the Amara Kosha, Shabdakalpadrumaha Vachaspatyam, Monier Williams Apte, Sarve Koshaha atra labhyante. So you will get this page has instructions on how to use it. You can install it either on your mobile or on your computer. So in at the same place, you will get input from all koshas. Say dhana ityasti, amara koshe kimasti iti jnatam. So shabda kalpadrume kimuchyate, dhana iti dhatuhu asti, vachaspatyam iti koshah asti, tatra kimuchyate. So everything you get in a single place. Okay, it's a very, very useful utility. Dhatuhu asti che dhatoho rupani sarvani atraiva labhyante. Dhana iti dhana shabdarthe dhatuhu asti. Tasya sarveshu lakareshu rupaha atra labhyate. You'll get everything basically. So dhatu pathe. So if you have multiple dhatus, there is dhana dhatuhu asti, dhana dhatuhu asti. So sarvamapi atra labhyate. Ekatra. So if you just install, it's fairly simple, nothing complicated. You have to install a dictionary tool like the Golden Dict or Color Dict. There are a few dictionary tools, and you get the dictionary files. You can keep adding whatever you want. So if you are interested in Vyakarana, you can find a Laghu Siddhanta Kaumudi. You'll find Kashika Siddhanta Kaumudi. Say, for example, if you have any of the Vyakarana Sutras, say, Iko Enachi. So if you just look at the Sutra, it will give you from the Ashtadhyayi, from the Siddhanta Kaumudi, from the Kashika, everything. Okay. So it's a very, very useful tool for both dictionary and for such Vyakarana texts. So it can be used for all. So you have iOS, Android, Windows, Mac. So there are different applications for different systems. So it is available for all systems. Okay. So you just go to this link. Okay. So I can also send you the link in the chat box. So if you just go to that link, you will have, you have all detailed directions also on how to use it. So it's called aupasana.com. You can even do a simple Google search for aupasana, AUPASANA, and Stardict. So Stardict is a dictionary format. So it will help you install searchable dictionaries in your system. It looks better than spoken Sanskrit. I mean, it also has spoken Sanskrit. I mean, spoken Sanskrit itself is also here. You can also get the inputs from that within this only. So it should be there somewhere. So spoken Sanskrit input is also found here. So I mean, spoken Sanskrit has also been integrated into this. So you will also get that.
at the same place. Okay. So one of my personal favorites, the first thing I get in any new computer is this. So have that golden dict, and you get, you have so many other koshas also, very, very useful. You have the Purana encyclopedia. Okay, so if you want to say, look up something called Arjuna. Okay, how there are many multiple Arjunas. So there is something called a Purana encyclopedia. So which will tell you all the index names of Mahabharata. So how many, where all do you find Arjuna there? How many different Arjunas, etc. Okay, so there is also a Purana encyclopedia which gives you details of how many Arjunas you find in the Purana and so on. Okay. So Amarakosha there is experimental, not really, it is fairly good. I have so far not found any errors. I use the Amarakosha very frequently. There might be a few errors, but it is all there. Definitely usable. Okay. So I think that's it. Any questions? Sorry. Where is the question? Can you type in Devanagari? Yes, you can type in Devanagari also. It will give inputs both ways. Say if you put Deva, you will also have these things in this one. This is offline. This whole dictionary is offline. I mean, you have to install it, but once you have installed it, you can use it offline. Okay. Any other questions? Sorry, I seem to have lost the audience list. Yeah. So if you have any questions, please raise your hands. Sure. Mm-hmm. I wanted to know about the dynamics of this sandhi gosho dhartra rastranam. Is there a ukara adesha here? Yes. Right. So, I mean, technically, if you look at it, there is a ukara adesha and then you have the guna sandhi. So, ghosha u becomes gosho. Okay. It's a visarga. I was wondering because. Yes, directly, yes. If you say Ghoshaha Dhartharashtrana, it won't be Ghoshaha Dhartharashtrana. It's not even, I mean, according to very technical grammar, it's not even Visarga Sandhi. You don't get a Visarga there. The R right. directly gets converted to Ukara and then Guna. But it is commonly, I mean, at the lower levels, it is thought of as a Visarga Utva Sandhi. Dhanyavada. Anybody else? Okay, so yeah, there was one more thing which somebody requested, but it's a common thing. So if when you're using this webinar, it is better if you can have some microphones or headphones, because then when you are talking, the other's voice will not echo. So either your normal mobile earphones can also be used or a headphone, so that there is no echoing of when we are talking. So otherwise my voice through the speaker will get echoed. Yes, Shobha Bhagini, Prashna Hasti. Yeah. Can you search for verbs like Vyanunadayan in this golden dict? You will not have with the upasarga probably, but if you look at nadayat, you should be able to get it. So nadayat is also not there, but beyond something you cannot have, I mean, it is impossible to have a kosha which will list all your forms.
So you should be able to know something that nadayat comes from nadadhatu. So if you do not know what is nadayati, then you will be able to find it. Okay, but if you don't know anything at all, it is difficult to find, because not all forms, especially for subantas, for tingantas, you might be able to find the forms, not with the upasarga, but without the upasarga, you might be able to search for the forms and get it. But for subantas, no dictionary will ever have the actual forms. They'll only have the pratipadika, not again for kridantas. For derived words, you will be able to, you should be able to understand something from shatru. So shatru is, if you know the dhatu, for the dhatu, you get the meaning. And from there, you should be able to go to the shatru. So I don't know if it is even possible to make such a kosha. So because the number of words is simply infinite. Where do you look up for the dhatu? Dhatu, that's why. So nadayati, you have the nadu. So if you just give the nadu, you will get the what are the different dhatus there, and you will get the forms also, nadati, nadataha, etc. And the nijan. If you want to know the dhatu itself, if you don't know the dhatu, then how do you guess it? I guess it's not possible. So if you give the forms, for example, if you know that that is nadayati is again, maybe it is difficult because it's a nijanta. So there is not the direct. So aha, so you don't know what is aha. So if you give there, you have the brudhatu and you have the aha, ahatuhu, ahuhu. So there you can find out. I mean, you can give the form and you can get the dhatu. So if you give aha, you get that brudhatu. Dhanyavada. Mahalakshmi. In the exercise 5, the second sloka, the Bhagavad Gita, Tasya Sanjanayan. So you have said the Pratapavan as Pratapa and Matuk. Matuk, what is Matuk? Pratyayam, is it? Matuk is a Pratyaya. You have Gunavan, Dhanavan, Buddhivan. So he who has Guna, Guna asya asteti Gunavan. So Dhanam asya asteti Dhanavan. So similarly, okay. Pratapaha asya asti. He who has Pratapa is Pratapavan. So it's Matuk Pratyaya. Okay. Matuk Pratyaya. Dhanyavada. Yes. Shriram. Yeah, I was just going to add that the Sanskrit lexicon has inflected forms available. So you can find a dhatu using As I said, even here the inflected forms are available. Okay. But again, there also... It's an online form. Online. There are many. Actually, there are multiple sites where you can get the dhatu rupas, the shabda rupas and so on. Right. But the thing is, my point was, if you are looking for something like Vyanunadayati, you may not be able to put it. Like the Upasargas and all, they would have not put it. The main dhatu. Yes. There are many things which will give you the this one. Okay. Thank you. Yeah. Nanda Kumar, Mohde. Yeah. In this installation help screen, on iOS, use the dictionary universal application. Can you help where to find that one? Yeah. Sure, if you do a search, you should be able to get it. I'm not sure. I'll do it. Okay. No, I haven't used iOS, so I use Windows. So I know where I get it. Okay. So. Okay. I'll search for it. No problem. Okay. Thank you. Okay. So I think we'll stop here for today, and we'll continue the next class. Dhanyavada.